दन्दद्वारान्तरादर्शामित्यविष्टाङ्गरीक्षिणीम् ईश्वरीं सर्वभूतानां तामेवोपये श्रियं हरिद्राचूर्णं समर्पयामि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीं मनमगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वम्पुरुषाणः अश्वपूर्वामृतमद्यामस्तिनाथ प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी सुजलां तांसो स्मिताविरण्य प्राकाराम् आर्द्राञ्जलन्तीं नृत्तां तर्पयन्तीं पुष्पाणि పెట్టండి నవగ్రహాలు ఒక్కొక్కటి ओम गांधो स्मिताविरण्य प्राकाराम् आर्द्राञ्जलन्तीं नृत्तां तर्पयन्तीं अग्ने स्थितां भक्तवर्णां तां योगपह्वये श्रियं चन्द्रां प्रभासामितदार्जलन्तीं श्रियं लोके देवदूतां दारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेण सदा त्वामुने आदित्यवर्णे तवतोति जातो वनस्पतित्ता वृक्षोत विवाह तस्यपराणि वरदानदन्तमायान्तराजाश्च वाक्या लक्ष्मीः उपैधिमां देवसखः कीर्तिश्चमनिनाथः आविर्भूतोऽग्निराश्वेऽस्मिन् कीर्तिवृद्धिं ददातु मे चित्तिवासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णतमेग्रहात् अगरुतुदीक्षति दण्डद्वारान्तरादर्शामित्युष्टाङ्गरीक्षिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियं मनसक्का ममागोदिं वाचं सत्यमजीमहि अशूरां भृगुमन्नस्तमये श्रीश्रयदामिषः कर्तमेन प्रजाभूता मयि सम्भवकर्तमान् श्रियं वासे मे कुले मातरं पद्ममालिनीं मल्లి పెట్టండి అవసరాలుగా ఒక పండు ఆపుకోండి మిగిలిన 3 పళ్ళు పెట్టుకోండి మీకు 5 పళ్ళు ఇచ్చింది కదా ఒకటి గణపతికి అయిపోయింది ఒక పండు ఆపుకొని మిగిలిన 3 పళ్ళు అక్కడ ఒకటి పెట్టండి కొంచెం చక్కెర వేయండి शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतमानं भवति शतायुः पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। श्री रमासे सत्यनारायण स्वामी एवं श्री भुनिला समेत श्री वेंकटेश्वर स्वामिनः परिपूर्ण अनुग्रह कृपा कटाक्ष सिद्धिरस्तु तथास्तु।